संक्रमणं संक्रमणं संस्कृत संक्रमणं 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 संस्कृत संक्रमणं। वंदे संस्कृत मातरम्। सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरी आश्वयुज बहुलसप्तम्याः शनिवासरस्य तदनु 20-उत्तर-2000 नवंबर 7 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाणा। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचिका जाह्नवी पुलवर्ति। वार्ता संपादकः श्री सामलमोहनवर्यः। अद्यतनवार्ताः। भारतस्य श्रीहरिकोटायाः अन्तरिक्षपरिशोधनाकेन्द्रात् ह्यः PSLV-C29 इत्यस्याः अन्तरिक्षनौकायाः कौण्ट्डौन् प्रारब्धम्। ह्यः मध्याह्ने 2:01 प्रारब्ध कौण्ट्डौन् 26 घण्टाः यावत् चलित्वा अद्य मध्याह्ने 2:03 इयं नौका अन्तरिक्षं प्रति गमिष्यति। इदम् अग्नियानं भारतस्य कृत्रिमोपग्रहं EOS-01 इत्यनेन सह 9 विदेशीयकृत्रिमोपग्रहान् आहत्य 10 उपग्रहान् एकवारमेव निर्णीतकक्ष्यासु प्रावेशयिष्यतीति च समाचारः। प्रमुखनगरेषु जलनिर्वहण संरक्षण प्रसारणार्थं तथैव घनव्यर्थानां समर्थतया निर्वहणार्थं च भारतकेन्द्रस्य आर्थिकशाखा प्रमुखनगराणां संस्थाभ्यः 19,400 कोटिरूप्यकाणि व्ययार्थं प्रदातुं संसिद्धः अभवत्। अस्मिन् सन्दर्भे आन्ध्रप्रदेशार्थं 16,300 कोटिरूप्यकाणि, तेलङ्गाणार्थं 22,200 कोटिरूप्यकाणि च आगन्तुम् अवकाशः वर्तते। भारते ह्यः पर्यन्तं करोनया प्रपीडितानां संख्या 84,00,000 सञ्जाता। तेषु 77 जनाः करोनां जितवन्तः। प्रायः 25,000 जनाः मरणं प्राप्तवन्तः। गत केवलं 24 घण्टासु एव 47,000 जनेभ्यः करोना धनात्मकमागतम्। 5 विधराज्येषु एतावता करोना द्वितीयोर्मिः आरब्धा। भारते सर्वे जनाः अपि करोना विषये इतोपि जागरूकतया व्यवहरेयुः इति वैद्यनिपुणाः संसूचयन्तः सन्ति। भारते CAA NRC प्रपत्रकद्वयस्य अनुमोदनविषये देहल्यां तथा च उत्तरप्रदेशे आन्दोलनकर्तॄणाम् इदानीन्तनसङ्केतं ये प्रदास्यन्ति तेभ्यः उत्तरप्रदेशसर्वकारपक्षतः भूरिधनम् उपायनरूपेण प्रदास्यामः इति उत्तरप्रदेशस्य मुख्यमन्त्री श्रीमान् योगी आदित्यनाथ वर्यः प्राकटयत्। नागार्जुनसागर समीपे 75 एकड़ परिमितभूम्यां प्रपञ्चे एव सुविशालबुद्धवनस्य निर्माणार्थं तेलङ्गाणासर्वकारः प्रयतते। अस्मिन् बुद्धवने पर्यावरणस्य सुन्दरप्रदेशाः, उपाहारशालाः, वसतिगृहाणि, कलाशालाः च भविष्यन्ति। प्रधानमन्दिरस्य महास्तूपं 70 पदोन्नतं 40,100 पदात्मकविशालं च भविष्यति। अस्य मासस्य 15 दिनाङ्कानन्तरम् एतस्य आरम्भः भवितुमर्हतीति च ह्यः तेलङ्गाणायाः IT मन्त्री श्रीमान् KTR वर्यः समसूचयत्। तिरुमलगिरिषु एव आञ्जनेयः जन्म प्राप्तवान् आसीत् इत्येवं विषयं ज्ञात्वा अपि एतं तिरुमलप्रदेशं TTD किमर्थं निर्लक्ष्यं करोतीति केषाञ्चन जनानां विमर्शनकारणात् TTD अधिकारी श्रीमान् जवाहर रेड्डी महोदयः पुराणानि इतरग्रन्थान् च अधिकृत्य परिशीलनं कुर्युरिति परिशोधकान् आदिष्टवान्।
भाग्यनगरे एकस्य रोगिवाहनस्य निमित्तं मार्गदर्शनाय बाब्जी नामकः ट्राफिक् आरक्षकः 2 किलोमीटर् यावत् पादाभ्यां धावित्वा भारतीयानां सर्वेषां प्रशंसां प्राप्नोति। परह्यः उद्योगकार्यं समाप्य गृहगमनानन्तरं रात्रौ 11 सप्तवर्षीया स्वस्य पुत्री शरण्या नाम्नी बालिका जनकाय शुभाशयान् एकस्मिन् कागदे विलिख्य अददात्। तेन आनन्दितः सः आरक्षकः अद्य मम कारणात् एकस्य रोगिणः प्राणरक्षणं सञ्जातमिति सन्तृप्तिं प्राकटयत्। अस्य मासस्य प्रथमदिनाङ्के बीजेपी कार्यालयस्य पुरतः स्वस्य शरीरस्य उपरि पेट्रोल् इन्धनं संस्थाप्य आत्महत्यायत्नं कृतः श्रीनिवासनामकः बीजेपी कार्यकर्ता 5 दिनानि यावत् यशोदा स्वायत्तवैद्यालये वैद्यं प्राप्नुवन् ह्यः प्रातः दिवङ्गतः। एतां वार्तां श्रुत्वा बीजेपी राज्याध्यक्षः श्रीमान् बण्डि सञ्जय महोदयः तस्मै श्रद्धाञ्जलिं प्राकटय्य अस्माकं यः कोऽपि कार्यकर्ता आत्महत्यायत्नं न कुर्यात्। 23-अधिक-2000तमे वर्षे स्वनेत्राभ्यां गोल्कोण्डराजप्रासादे केसरध्वजस्य दर्शनमेव अस्माकं लक्ष्यं भवेदिति च सर्वकार्यकर्तॄन् उद्बोधयत् इति वार्ताः। अद्यतनं सुभाषितम्। विषादप्यमृतं ग्राह्यं बालादपि सुभाषितम् अमित्रादपि सद्वृत्तम् अमेध्यादपि काञ्चनम्। अर्थात् विषात् अपि अमृतस्य ग्रहणं कुर्यात्, बालः वदति चेदपि उत्तमवाक्यं शृणुयात्, शत्रुजनात् अपि उत्तमव्यवहारं स्वीकुर्यात्, अपवित्रस्थलात् अपि कनकस्य ग्रहणं कुर्यादिति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। पाठयेम संस्कृतं जगति सर्वमानवान्।